अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायाम्। तमः क्रतुः पश्यति वीतशोको धातु प्रसादान् महिमानमात्मनः। अयि आध्यात्मिक वैज्ञानिक चेतना तत्पराः सुहृदः दर्शकाः ज्ञान विज्ञान सहकृताः सर्वविध सुखं च समवाप्तुकामाः अयि प्रिय प्रेक्षकाः। अभिनवम् अङ्कमादाय प्रणाम पुरस्सरं समुपस्थितो आवाम्। अहमेष नारायणदत्तः। अहं च एषः गवीशः। दर्शकाः, वार्तावल्याः समारम्भं कुर्मः वयं सुभाषितप्रस्तुत्या सह इति जानन्ति भवन्तः। तावद् अद्य किमस्ति विशिष्टम् अद्यतने सुभाषिते इति जानीमः सर्वादौ। गोपायितारं दातारं धर्मनित्यमतन्द्रितम् अकामद्वेष संयुक्त मनुरज्यन्ति मानवा। लोग उसी जनप्रतिनिधि से स्नेह करते हैं जो उनकी सुरक्षा को अपना कर्तव्य मानता है, लोक कल्याण में तत्पर रहता है, धर्मनिष्ठ न्यायप्रिय एवं सदैव सजग रहता है तथा कामना और द्वेष जैसी आसक्तियों से ऊपर उठकर निष्पक्ष भाव से राज्य का संचालन करता है। People feel affection for that leader who considers their safety his duty, works actively for public welfare, remains devoted to righteousness and justice, stays alert at all times, and governs impartially, rising above desires and hatred. सम्यक् अतन्द्रिताः सर्वकल्याणतत्पराः भवेयुः जनप्रतिनिधयः अथ तथा भवेम वयमपि। एवं भवेयुः सर्वे एव। एतदर्थं च सम्प्रति संक्षिप्ताः साप्ताहिकीः वार्ताः सन्ति प्रस्तूयमानाः। अन्ताराष्ट्रीय महिला दिवसावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मु अनेकेषु कार्यक्रमेषु भागं गृहीतवती। एतत्क्रमे सा कृषि खाद्य प्रणालीषु महिलानां भूमिका इत्येतद् विषयं समाश्रित्य वैश्विक सम्मेलनस्यपि उद्घाटनं कृतवती। तत्र स्वसम्बोधने राष्ट्रपतिना कृषेः महिलानां च भूमिका विशेषेण प्रतिपादिता। प्रधानमंत्री नरेंद्र मोदी असम यात्राक्रमे विविध विकास परियोजनानां शिलान्यासादिकं च कृतवान्, यत्र सिलचर नगरतः शिलांग सिलचर सम्पथस्य भूमिपूजनं, करीमगंज जनपदे कृषि महाविद्यालयस्य आधारशिलायाः स्थापनं प्रमुखतया स्तः। संसदि अर्थसंकल्पसत्रस्य द्वितीयं चरणं प्रचलति। तत्र प्रभुचर्चायाः पश्चात् एवं पुनः दायित्वं गृहीत्वा लोकसभाध्यक्षः सदने व्यक्तविश्वासाय साधुवादं पुरस्कृत्य संसदीय लोकतन्त्र व्यवस्थायां स्वम् अखण्ड विश्वासं व्यक्तीकृतवान्। देशे एलपीजी इत्येतस्य वातेन्धनस्य उपलब्धता विषये केन्द्र प्रशासनं समीक्षोपवेशनं विहितवत्। एलपीजी इत्येतस्य वातेन्धनस्य उपलब्धताम् उद्दिश्य सर्वत्र प्रबन्धनादिकं विहितमस्ति। वातेन्धनस्य भ्रष्टाचारितां संग्रहवृत्तिं च अवरोद्धुं केन्द्रीय गृहसचिवः सम्बद्धाधिकारिभ्यः निर्देशान् प्रादात्। इस्राएल, संयुक्त राज्य अमेरिका, ईरान इत्येतेषां देशानां मध्ये सततं प्रवर्तमानः अस्ति संघर्षः। एतस्मिन् काले शान्ति सुरक्षा विषयौ आश्रित्य ईरान देशस्य राष्ट्रपतिं डॉ मसूद पेजेश्कियन् इत्येतं प्रधानमन्त्री मोदी दूरभाषेण आलपितवान्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्येतेन दृढतया उक्तं यत् ईरान देशस्य खड्गद्वीपस्य समस्तानि सैन्यस्थानानि ध्वस्तानि इति। अथ तेन ईरान देशस्य निर्मिताय नवीनाय उच्चतमनेत्रे मोजतवा इत्येतस्मै घोषितः $1 अरब राशेः पुरस्कारः। 20-20 प्रारूपरायाः वर्ल्ड कप इत्येतस्याः क्रिकेट प्रतियोगितायाः भारतं न्यूजीलैंड दलं पराजित्य संवृत्त्यम् अनुक्रमं विजेतृदलं। भारतीय क्रिकेट नियन्त्रण मण्डलम् अवाप्त विजयाय भारतीय दलाय पुरस्कार राशिं घोषितवत्। प्रवाहि वार्ता प्रसारणात् परं क्रमः अस्ति आगतः वृत्तविशेषस्य प्रस्तुतेः। नारीतः नारायणी इत्येतद् भावख्यापकेन विशेष समायोजनेन आधृतमस्ति अद्यतनं हि वृत्तम्। पश्यन्तु वृत्तविशेषं हि एतम्। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमांश्रभिर्यजत्राः, स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिर्व्यसेमहि देवहितं यदायुः।
नारी निखिल जगतः आधारशक्तिः संचालिका मार्गदर्शिका च। भारतीय परंपरायां नारीणां भवति विशिष्टा भूमिका। जननी, भगिनी, पुत्री, भार्या इत्येतानि विभिन्नानि दायित्वानि निभालयन्ती नारी वस्तुतः भवति नारायणी स्वरूपा। ऐषमः अन्ताराष्ट्रिये महिला दिवसावसरे बेंगलुरुस्थया भारतीय विद्वत् परिषदा राष्ट्रसेविका समित्याः दिल्लीस्थस्य एकांशस्य शरण्या इत्यस्य सहयोगेन भारती नारीतः नारायणी इत्याख्यं भव्यं राष्ट्रियं सम्मेलनं दिल्लीस्थिते विज्ञानभवने समायोजितम्। द्विदिवसीये एतस्मिन् सम्मेलने देशस्य विभिन्नेभ्यः भागेभ्यः नारायणी स्वरूपाः स्वस्वक्षेत्रे नामधन्याः महिलाः सहभागितां कृतवत्यः। उद्घाटनसत्रे आध्यक्षीयम् उद्बोधनं राष्ट्रसेविका समित्याः प्रमुखसञ्चालिकया वी शान्ताकुमारी वर्यया कृतम्। दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा अपि मुख्यातिथित्वेन सम्प्राप्य नारीशक्तिविषये स्वकं कथ्यं समुद्धृतवती। आप सभी को मेरा बहुत बहुत प्रणाम। एतस्मिन् सम्मेलने विद्या, मुक्ति, शक्ति, संस्कृति, सिद्धि, कृति इत्येतेषु विषयेषु आधृतानि मुख्यानि 6 सत्राणि समभवन्। सर्वसन्दर्भेषु नारीतः नारायणीं यावत् जातायाः विकासयात्रायाः चर्चा तत्र समभवत्। विभिन्नसत्रेभ्यः च प्राप्ताः परिष्कारांशाः निर्णयाश्च अग्रे प्रवर्तनाय लब्धाः इति आयोजिकाः विज्ञापितवत्यः। कुलपतिपदासीनानां नारायणीनां, महिला गुरुकुलीयाचार्याणां, महिला सांसदानां, नेत्रीणां च सत्राणि तत्र आयोजितानि। सहैव योगधर्माध्यात्मनां त्रिवेणीरूपः साध्वी संगमः अपि भव्यतया सम्मेलनान्तर्गतम् आयोजितः। तत्रैव विभिन्नानां ग्रन्थानां, पत्रिकाणां च लोकार्पणमपि जातम्। स्वयं सिद्धा इत्याख्यस्य पुस्तकस्य लोकार्पणं केन्द्रीय शिक्षा मन्त्री धर्मेन्द्र प्रधानवर्यः कृतवान्। सम्मेलनस्य समापनसत्रे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या समुपस्थिता जाता। राष्ट्रपतिवर्या च विकसितभारतार्थं महिलानां विशिष्टां भूमिकां स्मारितवती। अथ राष्ट्रस्य विकासार्थं नारायणीनाम् अग्रत्वं प्रार्थितवती। भारती नारीतः नारायणी इत्याख्यः यः सङ्कल्पः परिषदा स्वीकृतः अस्य सिद्धिः भवतु। अथ नारायण्यः सततं नारीणां सर्वविधसाहाय्यार्थं मार्गदर्शनार्थं च तत्पराः स्युः। तदा एव नार्यः अपि सवेगं नारायणीत्वम् अवाप्य विकसितभारतपरे सङ्कल्पे अग्रणी भूमिकां प्रतिपादयिष्यन्ति। गवीषद्विवेदि विहितं वार्तावलीवृत्तं डीडी न्यूज़। खाने में मेरी क्वीन के लिए क्या है? किंग मटर पनीर, किंग बैगन भरता, किंग वेज पुलाव, किंग पालक पनीर कोफ्ता। ये सब किंग क्यों? क्योंकि ये सब बना है MDH किचन किंग से। का बॉस MDH किचन किंग, असली किचन किंग। MDH। टर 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 सिस्टर बीना का मैसेज आया है, अर्जेंट। लिखा है मेरे बच्चे के ट्रीटमेंट के लिए 1 लाख रुपए चाहिए डॉक्टर, तुरंत भेज दीजिए प्लीज। सिस्टर बीना, मैं पहले सिस्टर बीना को फोन करके पूछूंगी फिर भेजूंगी, क्योंकि मैं मूर्ख नहीं हूँ। वेल डन डॉक्टर। यूपीआई कहता है अगर पहचान के व्यक्ति से भी ऐसे मैसेज आए तो हो सकता है कि उनके मैसेजिंग ऐप हैक्ड हो। तो पहले नॉर्मल कॉल करके चेक करो और कहो मैं मूर्ख नहीं हूँ। जाइए आप भी किसी का टेस्ट लीजिए। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। Hey girls! Hi! Congratulations! आज तो पार्टी चाहिए। चैंपियन के साथ सेल्फी लेंगे। आइडिया, यही करते हैं पार्टी। पिज्जा पार्टी। ये
चल अपना कार्ड और पिन दे। मेरे कार्ड की डिटेल्स मैं खुद ही डालूंगी। आरबीआई कहता है अपना पिन, ओटीपी, सीवीवी या इंटरनेट बैंकिंग पासवर्ड किसी के साथ शेयर ना करें। ऑनलाइन बैंकिंग सिर्फ अपने कंप्यूटर, मोबाइल और सिक्योर नेटवर्क से करें। बाय गर्ल्स, कहाँ जा रही है? सुना नहीं, नो शेयरिंग। आरबीआई कहता है जानकार बनिए, सतर्क रहिए। विभाग अनेक, कंप्लेंट बॉक्स 1। किसी भी सरकारी दफ्तर, विभाग या बैंक से जुड़ी शिकायत के लिए pgportal.gov.in पर जाएं, रजिस्टर करें, संबंधित विभाग चुनें, शिकायत दर्ज करें और ट्रैकिंग आईडी नोट करें। एसएमएस या ईमेल पर एक्नॉलेजमेंट पाएं और शिकायत का जवाब सीधे मंत्रालय से प्राप्त करें। अब तक 1 करोड़ 12 लाख से अधिक भारतीयों ने भरोसा जताया। सीपी ग्राम्स, आपकी हर शिकायत का हल। अभी शिकायत दर्ज करें pgportal.gov.in। गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बनाएं। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। सम्यक् वृत्तप्रस्तुतेः परं साम्प्रतं क्रमः अस्ति वार्तावल्याम् त्रिज्या प्रभागान्तरभूतस्य संवादविशेषस्य। तर्हि अद्य संवादमाध्यमेन कस्मिन् विषये विशेषतः प्रतिपादनं स्यात् इति जानीमः अधुना। नमस्कारः दर्शकाः। भारतस्य वास्तविकम् अभिज्ञानं भारतीयशास्त्रपरम्परा माध्यमेन एव भवति, यत्र शास्त्रपरम्परायाः प्रचारप्रसाराय अनेके विद्वांसः संलग्नाः सन्ति। एतेषु एव विद्वत्सु अन्यतमः अस्ति वाचस्पतिः डॉक्टर दिव्यचेतनः ब्रह्मचारी। नमस्कारः, अभिनन्दनमस्तु आचार्यवर्य। नमस्कारः। काशी प्राचीनकालतः एव अध्यात्मनगरी इति नाम्ना प्रसिद्धा अस्ति, यत्र विद्यायाः प्राचुर्येण तत्र प्रसारः भवति। तत्र दत्तात्रेयमठविषये ज्ञातुम् इच्छामि यत् कीदृक् गतिविधयः तत्र सञ्चाल्यमानाः सन्ति। अत्र सर्वेभ्यः नमो नमः। अस्माकं दत्तात्रेयमठे अनेके तत्र सांस्कृतिककार्यक्रमाः भवन्ति। तेषु मध्ये अन्यतमः अयं यः शास्त्रीयः शास्त्रार्थ परंपरा संरक्षण तत्परः कार्यक्रमः त्रयोदशी शास्त्रार्थ सभा। अत्र प्रतिपक्षम् अस्माकं त्रयोदशी शास्त्रार्थ सभा भवति। एवञ्च अन्यत्र पर्व विशेषे कश्चन विलक्षणापि कार्यक्रमः आयोजितो भवति। अयं दत्तात्रेयमठः अस्माकं स्कंदपुराणे वर्णितः। अत्र नारदेश्वरः वर्तते, एवञ्च अत्रीश्वरः वर्तते, अनुसूयेश्वरः वर्तते, वासुकीश्वरः वर्तते। अत्र मध्याह्ने प्रतिदिनं पुराणे एवं लिखितं वर्तते खलु। अत्र प्रतिदिनं दत्तात्रेयः अत्र समायाति। एवञ्च अस्माकं सर्वत्र समाचारं प्रेषयन् नारदोपि यत्र समायाति। अतः अस्य मठस्य यथा नारदस्य उद्देश्यं समेषां ये सर्वे भवन्ति तैः साकं तस्य सम्बन्धः, तथैव अस्य अस्माकं मठस्य उद्देश्यं वर्तते खलु। सर्वैः जनैः सह अस्य शास्त्रसम्बन्धः यथा स्यात् तदर्थम् अस्य मठस्य ये स्वामिनः आसन् पूजनीया वन्दनीया अस्माकं गुरवः माधवानंद सरस्वती स्वामीपादाः, तैः इयं परंपरा संचालिता वर्तते। भवता उक्तं यत् पुराणेषु एतस्य मठस्य वर्णनं तत्र मिलति। कथं वर्णनम् अस्ति तत्र? कमपि श्लोकं स्मरति वा? इदानीं श्लोकः स्मर्यते स्कन्दपुराणे। एतेषाम् अस्माकं नारदादीनां शिवलिङ्गानां तत्र वर्णनं वर्तते। तत्र एकस्यां टीकायां तत्र संस्कृत टीका अस्माकं काशी खण्डोक्ता वर्तते। तत्र नारद शब्दस्य व्युत्पत्ति एका लिखिता, सा मया इदानीं स्मर्यते। अस्तु। नारम् अज्ञानं दमयति खण्डयति इति नारदः। अस्तु। तेन स्थापितः नारदेश्वरः, अर्थात् अज्ञाननाशकः नारदः, नारदस्य उपासकः शिवः,
एवं च अस्माकं भागवते आगच्छति विद्याम् इच्छेत् शिवात्। एतावता विद्याप्रदः देवतः नारदेश्वरः। अतएव अस्माकं मठे ये अधीयमाना छात्रा भवन्ति ते सर्वेषां प्रायः तत्र तत्र कार्यं तैः प्राप्यते एव। अत्र सन्देहः नास्ति इति अस्मदीयः अयम् अनुभवः। अस्तु आचार्यवर्य, तत्र अध्ययनाध्यापनेन सहैव शास्त्रार्थपरम्परा अपि प्रचलति, एवं भवता अधुनैव तत्र प्रतिपादितम्। एतस्याः शास्त्रपरम्परायाः कथं सञ्चालनं भवान् करोति, कदा कदा करोति, कथं विषयाः तत्र चिताः भवन्ति? अस्माकम् इयं या शास्त्रार्थपरम्परा विशिष्टा परम्परा काश्यां वर्तते। यतोहि इयं काशी काशते प्रकाशते इति काशी काशदीप्तौ दीप्तौ अपि एका दीप्ति वर्तते। प्रकाशेपि एका खलु विलक्षणः प्रकाशः शास्त्रार्थप्रकाशः। यतोहि अस्माकं भगवान् बादरायण ब्रह्मसूत्रे लिखति शास्त्रयोनित्वात्। शास्त्रं योनिः प्रमाणम् इति शास्त्रयोनिः। किमपि अस्माकं भारतीय संस्कृतौ किमपि वयं कार्यं कुर्मः, पर्वविशेषं वा उत्सवविशेषं वा, सर्वत्र अस्माकं शास्त्रस्य सम्बन्धः वर्तते। सत्यं। सर्वत्र अस्माकं संस्कृतेः मूलभूतं या संस्कृतभाषा वर्तते तस्याः सम्बन्धः वर्तते। सुष्ठु महोदय। इदानीम् अनेके एवं विषयाः आगच्छन्ति। कथं समाजे संस्कारः अस्ति, यज्ञोपवीत संस्कारः। चिन्तयतु, तस्मिन् संस्कारे परम्परा भिन्ना भिन्ना, अन्यस्मिन् क्षेत्रे कथं भवति, अन्यस्मिन् कथं भवति। यदा सन्देहाः तत्र आपतन्ति तेषां सन्देहानां निवृत्तये शास्त्रविचारः इति अस्माभिः सर्वैः क्रियते। अस्माभिः इत्युक्ते अस्माकं ऋषिभिः एवं इयं परम्परा संस्थापिता। तत्र अस्माकं बृहदारण्यकेऽपि आगच्छति। तथा च एतस्य पूर्वं तद् विद्यनामासीत् परम्परायां, पुनः कालक्रमेण तस्य नाम शास्त्रार्थपरम्परा। इदानीम् अस्याः परम्परा अपरं नाम वर्तते वाक्यार्थपरम्परा। इदानीम् अधुना अयम् एकः प्रकल्पः समागतः। अत्र शास्त्रार्थपरम्परायां किं भवति, कश्चन विषयः भवति। अस्माकम् उद्देश्यमस्ति या प्राचीन पद्धतिः वर्तते, विलक्षणा पद्धतिः, द्वाभ्यां मेलनेन किं भवति, द्वयोर्मध्ये यः संवादः स च कीदृशः संवादः, शास्त्रमूलकः, शास्त्रमूलकत्वात् संस्कृतमूलकः भवेत्। एवं नास्ति केवलं शास्त्रम् एव चिन्तयामः, तत् चिन्तयामः। शास्त्रस्य अन्तिमः प्रयासः वर्तते खलु जनसम्बन्धः। नाना तत्र एवं शास्त्रार्थः एकः विग्रहः कृतः अर्थयाच्यायां। शास्त्रस्य याच्या प्रसिद्धिः यः भवति, नाना जनसम्बन्धः प्रसिद्धिः। शास्त्रस्य यः अर्थः तस्य अर्थस्य नाना जनैः साकं, सर्वैः साकं यः अर्थः अस्माभिः विचार्यते, तस्य अर्थस्य सर्वैः साकं सम्बन्धः जायते, तदानीं शास्त्रार्थः अस्माकं सफलतां याति। एतदर्थम् एकः मया प्रकल्पः कल्पितः। प्रतिवर्षम् अस्माकं भवति तीर्थेषु सभा। अस्तु महोदय, एतस्मिन् विषये एव ज्ञातुम् इच्छामि स्म यत् काशीनगरे तु शास्त्रार्थसभानां प्राचीनतमः इतिहासः अस्ति। तत्र काशीनगरात् पृथक् अपि भवान् तीर्थेषु, विभिन्नेषु तीर्थेषु शास्त्रार्थसभानाम् आयोजनं कारयति। एतद्विषये वदतु। पूर्वस्मिन् काले सभा अभवन्, इदानीं तत्र न दृश्यन्ते, सभाः न भवन्ति। पुनः तत्र तीर्थेषु कथं संरक्षणं भवेत्, तत्र तीर्थेषु वयं कुर्मः तर्हि एकेन उपायेन महान् तत्र लाभः भविष्यति। तत्र एकस्मिन् मठे कुर्मः, ग्रामे कुर्मः, तादृशः लाभः न। तीर्थे सर्वेपि जनाः समायान्ति, अतः तत्र वयं कुर्मः, तदानीं जनानाम् उत्साहः भविष्यति। एवं च शास्त्रार्थं प्रति एका विलक्षणा भावना भविष्यति इति धिया अहं चिन्तयामि अयं कार्यक्रमः भवेत्। अपरस्य चतुर्भिश्च प्रकारैः विद्या उपयुक्ता भवति, आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन। तर्हि व्यवहारकाले यथा विद्या उपयुक्ता भवेत् तदर्थं भवान् शास्त्रसभानाम् आयोजनं पृथक् पृथक् भागेषु करोति।
तत्र यदा यदा भवान् पृथक् तीर्थस्थलेषु आयोजनं करोति तदा तत्र पृथक् पृथक् स्थलेषु यथा आचार्याः समभवन् तैः लिखिताः ग्रन्थाः समभवन् तान् ग्रन्थान् एव अधिकृत्य तत्रापि शास्त्रार्थसभानाम् आयोजनं भवति। यदस्माकं सर्वजनीनं सर्वग्राह्यं तादृशं पदार्थमादाय अस्माकं युवानः विद्वांसः विषयमादाय तत्र तत्र सा चर्चां कुर्वन्ति। अस्तु महोदय, यदा विकसितभारतस्य वार्तां वयं कुर्मः तर्हि भारतस्य शास्त्रपरम्परायाः संरक्षणं विना विकसितभारतस्य सङ्कल्पः नैव सम्भवः इति मन्ये। तर्हि एतस्यां यात्रायाम् एतादृशी शास्त्रपरम्परा कथं सहायिका भवितुमर्हति? अस्माकम् इयं त्रयोदशीया सभा वर्तते, एवं च तीर्थसभा या भवति, तां सभाम् अवलोक्य कियन्तः अस्माकं समीपे युवानः ये इंजीनियरिंग पठन्ति स्म, तत्र तत्र पठन्ति स्म, ते अपि चिन्तयन्ति कथम् अस्माकम् अत्र गतिः स्यात्। ते एवं चिन्तयन्ति अस्माकं शास्त्रार्थ परम्परा अत्यंत सूक्ष्मतया दृष्ट्या विचारं करोति, अतः इयं सूक्ष्म दृष्टि कथम् अस्मासु भवेत् तदर्थम् अत्र विचारः करणीयः। एवं च सूक्ष्म दृष्टि प्रदानेन नूतनस्य भारतस्य निर्माणे योगदानं भविष्यति इति मे मतिः। अस्तु महोदय, तर्हि भारतस्य प्रतिष्ठा भारतस्य शास्त्रपरम्परा माध्यमेन एव अस्ति। शास्त्रपरम्पराणां प्रचारप्रसारे भवत्सदृशाः विद्वांसः तत्र संलग्नाः सन्ति, ये यूनः सम्प्रेरयन्ति। अत्र वार्तावल्यै भवता समयः प्रदत्तः महोदय, भवते बहुशः धन्यवादाः। नमस्कारः। भवत्यै अस्माकं पक्षतः धन्यवादः। सिप सिप जीरा सिप जीरा सिप, MDH का जलजीरा जीरा सिप, जीरा सिप जीरा सिप, प्यास बुझाए ठंडक लाए सबको भाए जीरा सिप, MDH का जलजीरा जीरा सिप। जीरा सिप, असली रिफ्रेशिंग, असली स्वाद, असली मजा। इन्होंने हेल्थ इंश्योरेंस नहीं लिया और हॉस्पिटल्स के लाखों के बिल चुकाने में अपनी सारी सेविंग्स गवा दी। और इन्होंने पॉलिसी बाजार से हेल्थ इंश्योरेंस लिया, जेब से एक भी पैसा खर्च नहीं हुआ और पॉलिसी बाजार ने कैशलेस क्लेम दिलवाने में इनको पूरा सपोर्ट किया। तो रिस्क मत लो, पॉलिसी बाजार से 1 करोड़ का हेल्थ इंश्योरेंस सिर्फ 525 रुपए महीने से शुरू। जरा सी हंसी दुलार जरा सा, जरा सी अनबन प्यार जरा सा, यही तो अमूल है स्वाद इंडिया का, यही तो अमूल है टेस्ट ऑफ इंडिया। टर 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 सिस्टर बीना का मैसेज आया है, अर्जेंट। लिखा है मेरे बच्चे के ट्रीटमेंट के लिए 1 लाख रुपए चाहिए डॉक्टर, तुरंत भेज दीजिए प्लीज। सिस्टर बीना, मैं पहले सिस्टर बीना को फोन करके पूछूंगी फिर भेजूंगी, क्योंकि मैं मूर्ख नहीं हूँ। वेल डन डॉक्टर। यूपीआई कहता है अगर पहचान के व्यक्ति से भी ऐसे मैसेज आए तो हो सकता है कि उनके मैसेजिंग ऐप हैक्ड हो। तो पहले नॉर्मल कॉल करके चेक करो और कहो मैं मूर्ख नहीं हूँ। जाइए आप भी किसी का टेस्ट लीजिए। कम ब्याज पे लोन चाहिए, वो भी ऐप से। वाह, फंसा। अनजान ऐप से बचें। RBI कहता है जानकार बनिए, सतर्क रहिए। इच्छाओं की कोई उम्र नहीं होती, आज हो या कल आंखों में हरदम चमकती, कल भी रहे आज के ठाट, ना हो टेंशन रिटायरमेंट के बाद, हाँ करनी है तैयारी NPS जरूरी है। छोले बने तो गोल्डी छोले मसाले, जहाँ जाए रिश्ते बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश।
शोभनः संवादः। प्रियवीक्षकाः, अयि संस्कृतसमीक्षकाः, संवादात् पश्चात् समयः अस्ति एषः संस्कृतसङ्गीतनिर्झर्याः इति। तर्हि किमस्ति अद्य विशिष्टं संस्कृतसङ्गीतनिर्झर्याम् इति स्वयमेव अनुभवन्तु इह। यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् गिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुषारथिरश्वानि वयन्मनुष्यान्नेनीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। सुमधुरम् एतत्। अयि वार्तावली परीक्षकाः दर्शकाः, भवतां समेषां प्रेम्णा वयं सदैव भवामः हृष्टाः। दर्शकानां स्नेहेन सर्वतः स्निग्धाः च वयं प्रतीक्षारताः भवामः प्रतिक्रियाद्यवाप्त्यर्थमपि। अस्तु, साम्प्रतं तु वार्तावल्याः विनिर्धारितः अर्धहोरात्मकः समयः समाप्तः। आगामि अङ्के पुनर्नवाङ्कम् आदाय पुनरायास्यामः इति उद्घोषयन्तः तावत् सर्वं शिवं स्यात् इति शुभाशंसनं नः। तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। नमः शिवाय शिवसङ्कल्पगुं हृदया